तृतीय स्कंदः अथ पंचदशोऽध्यायः 15th chapter from sloka 21. श्रीरूपिणी क्वणयति चरणारविन्दम् श्रीरूपिणी क्वणयति चरणारविन्दौ श्रीरूपिणी क्वणयति चरणारविन्दौ लीलाम्बुजेन हरिसद्मनिमुक्तदोषा लीलाम्बुजेन हरिसप्तविमुक्तदोषा लीलाम्बुजेन हरिसप्तविमुक्तदोषा संलक्ष्यते स्फटिककुड्य उपेतहेम्ये संलक्ष्यते स्फटिककुट्य उपेदहेम्नि संलक्ष्यते स्फटिककुट्य उपेदहेम्नि सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः यत्नः सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः श्रीरूपिणी क्वणयति चरणारविन्दौ लीलाम्बुजेन हरिसम्परिमुक्तदोषा हरिसत्मनि लीलाम्बुजेन हरिसप्तविमुक्तदोषा संलक्ष्यते स्फटिककुट्य उपेदहेम्नि सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः वापीषु विद्रुमतटा स्वमलामृताप्सु प्रेक्ष्यान्वितानि जवने तुलसीभिरीशम् अभ्यर्चति स्वलकमुन्नसमीक्ष्य वक्त्रम् उच्छेषितं भगवतेत्यमताङ्गयच्छ्रीः व्रजन्त्यगभिदो रचनानुवादात् व्रजन्त्यगभिदो रचनानुवादात् शृण्वन्ति येऽन्यविषया कुकथामतिघ्नीः शृण्वन्ति येऽप्यविषया मदिग्नीः शृण्वन्ति येऽन्यविषया कुगतामदिग्नीः यास्तु श्रुता हतभगैर्नृपिरातसाराः यास्तु श्रुता हतभगैर्नृपिदात्तमसाराः यास्तु श्रुता हतभगैर्नृपिदात्तसाराः तान् तान् क्षिपन्त्य शरणेषु तमः सुहन्त तान् क्षिपन्त्य शरणेषु तमः सुहन्त तान् क्षिपन्त्य शरणेषु तमः सुहन्त यन्न प्रजन्यगभिदो रचनानुवादात् शृण्वन्ति येन विषया कुगुतामदिग्नीः यास्तु श्रुता अदभगैर्निबिदात्तसाराः तान् क्षिपन्त्य शरणेषु तमः सुहन्त तेभ्यर्थिताम् अपि च नो नृगतिं प्रपन्ना ज्ञानं च तत्त्वविषयं सह धर्म यत्र
भगवतो वितरन्त्यमुष्य सम्मोहिता विततया बत मायया ते यच्च व्रजन्त्य निमिषा वृषभानुवृत्त्या यच्च व्रजन्त्य निमिषा वृषभानुवृत्त्या यच्च व्रजन्त्य निमिषा वृषभानुवृत्त्या दूरे यमायुपरिणस्पृहणीयशीलाः दूरे मया कपिरिणस्तु दूरे यमायुपरिणस्पृहणीयशीलाः दूरे यमाहि परिणस्पृगणीय दूरे यमाहि उपरिन स्पृहणीयशीलाः दूरे मया हि उपरिणस् यमाहि दूरे यमाहि दूरे यमाहि स्पृगणीयशीलाः दूरे यमाहि स्पृगणीयशीलाः भर्तुर्मितस्तु यशसः कथनानुरागवैक्लव्यबाष्पकलया पुलकीकृताङ्गाः भक्तुर्विदसुयशय कदनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः भर्तुर्विदसुयशय कदनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः यच्च व्रजन्त्य निमिषं वृषभानुवृत्त्या दूरे यमाहि उपरिणस्पृगणीयशीलाः भर्तुर्मिदसुयशमकदनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यम् दिव्यं विचित्र विबुधाग्र्य विमानशोचिः आपुः परामुदमपूर्वमुपेत्य योगमाया बलेन मुनयस्तदथो विकुण्ठम् तस्मिन्नतीत्य मुनयः षडसज्जमानाः तस्मिन्नदीत्य मुनयः षडसन्त्यमानाः कक्षा समानवयसावत सप्तमायाम् कक्षा समानवयसावद सप्तमायाम् देवावचक्षत गृहीत गतोपराद्य केयूरकुण्डल किरीट विटङ्कवेशौ केवावचक्षत गृहीत गदौपरात् केयूरकुण्डल किरीट विटङ्कवेशौ देवावचक्षत गृहीत गदौपरात् पराद्य केयूरकुण्डल किरीट विटङ्कवेशौ
तस्मिन्नदीत्य मुनये षड संयमानाः कक्षा समान वयसावद सप्तमायाम् देवावचक्षद गृगीत गदौपनात्य केयूर कुण्डल किरीट विडङ्ग वेषौ मत्तद्विरेपवन मालिकया निवीतौ विन्यस्तयासित चतुष्टय बाहुमध्ये वक्त्रं मृगा कुटिलया स्फुट निर्गमाभ्याम् रक्ते क्षणेन च मनाग्रवसन्दधानौ द्वारेतयोर्निविविशुर्विशतोरपृष्ट्वा द्वारेतयोर्निविविशुर्विशदोरपृष्ट्वा द्वारेतयोर्निविविशुर्विशदोरपृष्ट्वा पूर्वायता पुरटवज्रकपाटिकायाः पूर्वायता पुरणवज्रकपाटिकायाः पूर्वायता पुरणवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयस्व दृष्ट्या सर्वत्र ते विषमया मुनयस्व दृष्ट्या सर्वत्र ते विषमया मुनयस्व दृष्ट्या ये सञ्चरन्त्यवहिता विगता विशङ्काः ये सञ्चरन्त्य विगता विशङ्काः ये सञ्चरन्त्य विगता विशङ्काः विशदोरपृष्ट्वा पूर्वायता पुरणवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयस्व दृष्ट्या ये सञ्चरन्त्य विगताभिशङ्काः तान् वीक्ष्य वातरशनान् चतुरः कुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्कलयताम् अतदर्हणान्तौ तेजो विहस्य भगवत् प्रतिकूलशीलौ ताभ्यामिषत्स्व निमिषेषु निषिध्यमानाः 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 स्वर्हत्तमाह्यपि हरे प्रतिहारपाभ्याम् स्वर्हत्तमाक्यपि हरे प्रतिहारपाभ्याम् स्वर्हत्तमाक्यपि हरे प्रतिहारपाभ्याम्
ऊचुः सुहृत्तमददीक्षितमङ्ग भङ्ग ईशत् सुकृतमदिदीक्षित भङ्गईषु ईशत् ईषदे सुकृतमदिदीक्षित भङ्गई ईषदे कामानुजेन सहसात उपप्लुताक्षाः रामानुतेज सहसाद उपस्नुताक्षाः उपप्लुताक्षाः उपप्लुताक्षाः कामानुतेज सहसाद उपप्लुताक्षाः ताप्यामिषत्स्वनिमिषेषु निशित्यमानाः स्वर्हत्तमाख्यपि हरे प्रतिहारपाभ्याम् ऊचु सुकृत्तमदि कृषितमङ्ग ईषदे कामानुतेज सहजास उपप्लुताक्षाः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविंद गोविंद प्रेमिके सद्गुरु महाराज की जय।